प्रचोदयात् दीपं नमस्काराणि कृत्वा जय हर पार्वती पदे हर ताराबलं चंद्रबलं देवा विद्याबलं देव शरण्ये त्र्यंबके गौरी नारायण नमोस्तुते महादेव महेश्वराभ्यां नमः चंद्राभ्यां नमः अरुंधति प्रतिष्ठाभ्यां नमः महाभागवतेभ्यो नमः श्री गुरुचरणारविन्दाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः दिव्यप्राणाय नमः संभवे स्वाहा शंकराय स्वाहा शाम्बाय स्वाहा सुधार नमः सुभार नमः साडवे नमः भवानी विदे नमः भूतिधार नमः मंत्रवान्तकार नमः ओम त्रिनयनार नमः श्रीकंठार नमः ओंकारांतकार नमः शिरवार नमः ओंकार नमः अभवार नमः भर्गार नमः भीमान नमः ज्योतार नमः माक्षाम हे सुरार नमः ईश्वरार नमः महादेवाय नमः उत्तिष्ठो అనుకోండి యజమాన శివపార్థ దుర్తక్షేద్వార శ్రీ పరమేశ్వర పరమేశ్వర మహాజంభురాజ్ఞా రుద్రమూర్తి సన్నిధి అస్మిన్ వర్తమాన వ్యవహారిక ఆంధ్రమానిన సంవత్సర ఉత్తరాయణే వసంతృతౌ వైశాఖమాసే శుక్లపక్షే పంచమ్యాం వాసరః భానువాసరే శుభనక్షత్రే శుభయోగే శుభకరణే మహేష్టాయాం స్వపదతో అస్మిన్ దేశస్మిన్ క్షేత్రే అస్మిన్ గ్రామే कृतवस्त्र ब्राह्मणानां चातुर्वर्णानां निज कुलाचार अनुष्ठान पुत्रमित्र कलत्रदासदासी दैवमलिज्ञा संपन्न सौभाग्यबलावाप्यर्थं देशोऽयं निर्भद्रविहितं क्षामणां महामारी प्रवेश अग्नि भय ज्वर चोर सकल भय निवारणार्थं सर्वसस्यमूर्तितं वापि कुलतागारं सर्वदा जलसम्मुच्यर्थं वर्ष संपूर्णता सिद्ध्यर्थं क्षामणां महामारी प्रवेश अग्नि भय ज्वर चोर सकल भय निवारण सिद्धि द्वारा सर्वेषां भक्तानां सुखानुभवप्राप्त्यर्थम् यजमानस्य यथा न्यायपरिपालनासिद्धं क्षेत्र दिनदाभियुक्त्यर्थम् उत्सव परदाभियुक्त्यर्थम् गंगा प्रवाह मासुमल्लिका जलस्वानुग्रह परिपूर्णदासिद्धम् अस्य यजमानस्य धनंजयगोत्रप्राप्तवच पितरानामदेश धर्मवच जहाकर्माणां सह कुटुम्बानाम् अस्माकम् अनुकोटि सह कुटुम्बानां सह परिवाराणां शिव वेंकट सागर वर्म नाम देशा प्रज्ञा धर्मपत्नी समेत सह कुटुंबस्य सूर्य नरसिंह मुरलीकृष्ण राजु नाम देशा सौभाग्यवती कृष्णप्रिया धर्मपत्नी समेत चिरंजीवी श्री अण्ण नाम देशा मातृश्री सूर्यकांतम्म नाम देव जन्म नक्षत्रवशात् नाम नक्षत्रवशात् जन्मराशिवशात् नामराशिवशात् जन्मलग्नवशात् नामलग्नवशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेभ्यः सुप्रकाशमान अतिशय शुभ एकास्थानबलावाप्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजयफलसमर्थ्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं प्रभरां भासितमल्लिका तिलस्वानुग्रह परिपूर्णदासिद्ध्यर्थं श्री रुद्रमूर्तये नमः अनुग्रह परिपूर्णदासिद्ध्यर्थं शंकर जयंती पर्वकाले आरुद्रोत्सवांगत्वेन आदौ रुद्रमूर्तये नमः ध्यानावधान महारुद्राभिषेकं करिष्ये ध्यान आवाहन षोडशोपचार पूजाञ्च करिष्ये आदौ निर्विघ्नेन परिसमाप्त्यर्थं श्री महागणाधिपति पूजाञ्च करिष्ये कलशस्य रुद्रकण्ठे विष्णुसमास्थितः मूले ततुस्तो ब्रह्मावध्ये माधुरा कुशोदधारा सर्वे सप्तभीमावसुन्धरा वेदोदिवेदस्सामवेदोधर्मणः कलशामुसमास्थिताः गायत्री देव सावित्री रामचुपश्चेरिजा आयादेवोगाथं दशस्यारकाः गोदामेश्वरी नर्मदा सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु कलशे उद्वाद्यवदा वाक्या अक्षरिलोचाभिः सम्भूत्य तेनोदकेन पूजा द्रव्याणि
वै देवम् आत्मानं च संप्रोक्ष्य असुरी देवरत्नादिष्ट परब्राह्मणो देहिरोगम् युवपश्येव सूर्यमुच्चरम् गमनमते मया स्वस्ति अमृतं वै प्राणामृतमावाहनामेवास्तानमुक्तसाधुसर्वगन्धमाधायावयोगावसरकं दावकुन्दमिति भावेन बिम्बेऽस्मिन् सन्निधिं प्रसीद प्रसीदास्तामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन् ज्योतिभिस्सेदसादनं हे महागणाधिपतये नमः ध्यायामि आवाहयामि आसनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि स्नानम् ॐ आभोगिष्यामयोगस्नानमूर्धे ददातनाय लक्ष्मणमूर्तस्तस्य भार्यदेहनः तस्मारङ्गमामवोयस्य क्षयाय जिम्बदा गणाधिपतये नमः औपचारिकस्नानं समर्पयामि स्नानानन्तरम् आचमनीयं समर्पयामि अभिवस्त्राशुभसलानिश्याभिधेन भूयमानाः भुजन्द्रावर्तवेणु हिरण्यायश्वादिनो अक्षतां समर्पयामि यज्ञोपवीतं परमं पवित्रं सहजं भ्रष्टायुष्यमध्यं ऋतुं च गुणं यज्ञोपवीतं स्वसोताकम् अक्षतां समर्पयामि कम्भकं जाने सुगन्धिं पुष्टिवर्धनम् तस्मिन् धारयामि गन्धद्वारां दुरादर्शामि पुष्टाग्रेशने श्रीमहागणाधिपतये नमः श्रीगन्धां धारयामि पुण्डरीकानि समुद्रस्य ग्रहायिने अलङ्करणार्थम् आभरणार्थम् हरिद्रादिकुङ्कुमचूर्णानि पुष्पाक्षतैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ जटिकर्णकाय नमः ॐ विगताय नमः ॐ गणाधिपाय नमः ॐ गणाध्यक्षाय नमः ॐ गजाननाय नमः ॐ सूपकर्णाय नमः ॐ स्कन्दपूर्णाय नमः सिद्धिप्रदायकाय नमः श्री महागणाधिपतये नमः परिमलपत्रपुष्पाणि समर्पयामि वनस्पतिरसोऽपि गन्धाढ्यो धूपोत्तमः धूपोऽयं महागणपतये नमः दिव्यपरिमलधूपमाग्रापयामि साक्षात् दर्शयामि धूपदीपान्तरं सुधामणीयं समर्पयामि ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं स्वर्तेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि श्रीमहागणाधिपतये नमः अवसरार्थं नारिकेल द्राक्षफलनानाविधफलमहानैवेद्यं कदलीफलमहानैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तोपादप्रक्षाल्यं समर्पयामि हस्तोपादप्रक्षाल्यानन्तरं आचमनीयं समर्पयामि समर्पयामि ॐ हिरण्यपात्रं दर्शयामि समर्पयामि नमः पार्वतीपतये सुमनश्चैकदन्तश्च कपिलो गजकर्णकः बालचन्द्रोपकर्णो हेरस्कन्दपूर्वजः षोडशैकानि विद्यान्ते विवाहे च प्रवेशे जगमेता सङ्ग्रामे सर्वकालेषु विघ्नस्तस्य न जायते विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् पुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि यस्य स्मृत्यादिना मुक्त्यादिव पूजा क्रियादिषु मूलं सम्भोगाम्य विपुलन्दगणाधिपा मन्त्रहीनं क्रियान् भक्तिहीनं गणाधिपा यत्पेदं मया देवा प्रियपुरन्दस्य ध्यानावाहना विघ्नपति पूजा भगवान् सर्वात्मकः महागणपतिः सुप्रीदान् प्रसन्ना वरदा भवतु श्रीमहागणपतिप्रसादं यजमानस्य प्रजा गृह्णामि प्रजा गृह्णातु सर्वगं हृदये पापं दुर्वासु स्वप्ननाशिनी संपूर्ण अनुग्रहकटा
मोक्षफलसिद्धिरस्तु यज्ञेन यज्ञमयन्त देवाः धर्मान्यधमान्येहनाकं नहि वानसजन्ते पूर्वे साध्यासन्ति देवाः यथास्थानं प्रवेशयामि पूजाकाले विघ्नेश्वर महाजय आवाहयामि सिंहासनं समर्पयामि समर्पयामि शुद्धोदकस्नानम् आभोजिष्ठामयो शुद्धोदकस्नानं समर्पयामि परमानन्दभोगात्तो विभक्तिर्जनोत्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि प्रतिदिने शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि सद्यो जातं प्रपद्यामि सद्यो जातं वच्चित्रेण पवित्रेण सूर्यस्य रश्मिः स्थापयामि ओम आपोहिष्ठामयो अम्मय तस्मात् अरङ्गमो यस्य क्षया विश्वतस्वामवृत्तियं भवाराजस्य रथे स्नापयामि पूर्वस्नानानन्तरं अकारितं जिष्णोरस्वस्य भाजिनः स्थापयामि जगत्कारानन्तरं सप्तर्षाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषमन्त्रेण शुद्धोदकेन स्नापयामि ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवतोदैतवे नमः नमस्ते अस्तुभन्वने बाहुभ्यामदने नमः यादयिष शिवतमासितं बभूवते स्तनभाचन्दमया गिरिचन्दाभिजागजेः शिवां गुरुप्रदां गुरुमाधिगं जेष्ठुर्गं जगदागिरिसाक्षावदामसि यथा न सर्वविद्यगत यक्ष्मगुं समरा जम्पयन् सर्वाश्चयादुधान्यः दृष्टवे नमो बाहुभ्यां अस्मन्निधेहितं नमः अस्तु भगवन् विश्वेश्वराय महादेवाय त्रिपुरान्तकाय त्रिकालाय कालाग्नि नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय नमः नाम्ये बिजाञ्जपतये नमो नमः वृक्षे
हरिकेशेभ्यो हरिकेशाय विद्याजिने नामपतये नमो नमो हरिकेशायोपवीतिने पुष्टानामपतये नमो नमो भवस्य हेतेर्गतामपतये नमो नमो विद्यायतसाविदेक्षेवानामपतये नमो नमः स्तोताय हन्त्याय वनानामपतये नमो नमो हितायपतये वृक्षाणामपतये नमो नमः देवाय कक्षाणामपतये नमो नमो सुगन्धये वस्पताय योजनामपतये नमो नमः क्षेत्रभूताय कंददेवतीनामपतये नमो नमः कृष्णवीराय धावते दत्तनामपतये नमः नमः प्राणाय निर्व्याधिनामपतये नमो नमः सर्वभाय निजङ्गिने तेनामपतये नमो नमो निजङ्गिनन्दिमते तत्कराणामपतये नमो नमो वञ्चरे परिवञ्चरे सायुनामपतये नमो नमो निशेरवे परिचरायारण्यानामपतये नमो नमः स्रकाभिभ्यो दिगागुंसभ्यो मुष्टदामपतये नमो नमो सुमभ्यो नक्तञ्जरभ्यो प्रकृन्तानामपतये नमो नमः मुष्टिजले गिरिकराय कुलञ्जानामपतये नमो नमः सुमभ्यो गङ्गाभिभ्यश्च नमो नमः तन्वानेभ्यो प्रकृन्तानेभ्यश्च नमो नमः आयस्यभ्यो विशुद्धश्च नमो नमो सिद्भ्यो विशुद्धश्च नमो नमः आसीनेभ्यश्च यानेभ्यश्च नमो नमः स्वभ्यो जाग्रद्भ्यश्च नमो नमः तिष्ठभ्यो गावद्भ्यश्च नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः अष्टेभ्यो अष्टपतिभ्यश्च नमो नमः यादिनीभ्यो विद्युन्नीभ्यश्च नमो नमः गणाभ्यश्च नमो वृत्तेभ्यो वृत्तपतिभ्यश्च नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः कर्मायेभ्यश्च नमो नमः भूमिष्ठेभ्यो निषादेभ्यश्च नमो नमः ईशभ्यो भगद्भ्यश्च नमो नमो नमयभ्यश्वनिभ्यश्च नमो नमः स्वभ्यश्वपतिभ्यश्च नमः नमो भवाय रुद्राय नमः शिवाय पतये नमो नीलकण्ठाय नमः केशाय नमः सहस्राक्षाय नमो शिवविष्टाय नमो वेदिष्टमाय हेतुमते नमो हस्वाय वामनाय नमो बृहदे जवर्धीयसे नमो संवर्धने नमो क्रियाय च प्रदाय नमः आश्रयाय नमः श्रीक्रियाय देव्याय नमो पूज्याय च नमः श्रोदस्याय दीप्याय च नमो ज्येष्ठाय निष्ठाय नमो पूर्वजाय च परजाय नमो मध्यमाय च नमो जगन्याय गच्छयाय नमः सोऽस्म्याय प्रदर्याय नमो याम्याय क्षेम्याय नमो पूर्वज्याय कल्याय नमः स्वाख्याय च अन्याय नमो वक्याय वक्ष्याय नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च आशुताय नमः श्रवाय च हिन्दते च नमो कर्मिणे च वर्धिने च नमो ब्रह्मिणे च कवर्धिने च नमानि च सुधाय च नमो दूताय च सहिताय च नमो निशिङ्गिले च सुधिमते च नमः तीक्ष्णे च वेचाय दिने च नमः स्वायुधाय च सुनिमने च नमः सत्याय च मध्याय नमः काट्याय च दीप्याय नमः सूर्याय च सरस्याय नमो नाद्याय च वैचिन्दाय च सूर्याय च वज्राय च मोमजाय च वर्षाय च नमो वेग्याय च विद्युत्याय च नमः इन्द्रियाय च सत्याय च नमो वास्याय च निष्क्रियाय च नमो वास्तव्याय च वास्तवाय च ओम हर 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 नमः सोमाय च नमः सायन्द्राय च हरणाय च वरस्ताय च वसुदेवाय च नमो भीमाय च भीमाय च नमो देवाय च देवाय च नमो हरिये नमो वृक्षेभ्यो देवताराय नमः शिववे नमः शिखराय च महेश्वराय च नमः शिवाय च शिवराय च विद्याय च पूज्याय च नमस्कार्याय च नाद्याय च वशिष्ठाय च भेद्याय च नमस्कार्याय च वाक्याय च प्रकाश्याय च नमः विद्याय च चिराय च मंत्रभजने च वलसये च नमो गोष्ठ्याय च सत्याय च केशाय च नमः काट्याय च कपरेशाय च नमो वेद्याय च वेश्याय च नमः प्रागुंसव्याय च सत्याय च सुष्याय च अर्च्याय च नमो लोक्याय च नमः ओर्व्याय च सूर्याय च नमः पर्णाय च हित्याय च नमः भगवानाय च नमः विप्रक्षितवे च नमः वक्किरिकेभ्यो देवानां देवेभ्यो नमः विक्षिरिकेभ्यो नमः विचित्रकेभ्यो नमः नादेभ्यो नमः वीरकेभ्यो
अग्ना विष्णु सजोषसे मावर्धन्तु वाङ्गिरः निर्वाजे विरागदं वाजश्च मे प्रथवश्च मे प्रेतिश्च मे प्रतिश्च मे धीतिश्च मे कृतिश्च मे सरश्च मे शोभश्च मे रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे मानश्च मे मानः मे ज्ञानश्च मे दुश्च मे चित्तश्च महादीनश्च मे वाक्च मे मनश्च मे रसश्च मे रक्षश्च मे श्रोत्रश्च मे दक्षश्च मे बलश्च मे भोजश्च मे दाश्च मे आयुश्च मे शरीराश्च मे वन्यश्च मे भावश्च मे मश्च मे मनश्च मे देवाश्च मे महिमाश्च मे भूतश्च मे विशिष्ट मे सुरश्च मे सुपतश्च मे रक्षश्च मे रक्षिश्च मे वृद्धश्च मे युक्तिश्च मे वृद्धश्च मे वृद्धश्च मे कामश्च मे कामश्च मे गौरश्च मे भद्रश्च मे श्रेयश्च मे वस्यश्च मे यश्च मे भद्रश्च मे मे दीनश्च मे रजश्च मृदश्च मे यक्ष्मञ्च मे नामयश्च मे जीवाश्च मे दीर्घायुष्मञ्च मे नविश्च मे भयश्च मे सुरश्च मे शयनश्च मे दोषाश्च मे सुदिनश्च मे सोनुराज मे भयश्च मे रजश्च मे शक्तिश्च मे सुवीतिश्च मे धृतिश्च मे वृष्टिश्च मे इंद्रश्च मे वैश्च मे रायश्च मे पुष्टश्च मे मे प्रभुश्च मे भुज मे भूयश्च मे पूर्णश्च मे पूर्णश्च मे विदिश्च मे भूयवाश्च मे नश्च मे प्रियश्च मे यवाश्च मे भाषाश्च मे दिलाश्च मे मुक्ति मे लक्ष्मणार्यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुश्च मे वसुश्च मे कर्मच मे शक्तिश्च मे ठश्च मे मश्च वैदिश्च मे गदिश्च मे यज्ञश्च वैन्द्रश्च मे दोमश्च वैन्द्रश्च मे रविश्च वैन्द्रश्च मे सरस्वती च वैन्द्रश्च मे पूषा च वैन्द्रश्च मे बृहस्पतिश्च वैन्द्रश्च मे मित्रश्च वैन्द्रश्च मे वरुणश्च वैन्द्रश्च मे अकुंजश्च मे रश्मिश्च मे राम्यश्च मे अधिपतिश्च मौपाकुंजश्च मे जयामश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च महाश्विनश्च मे विष्णुश्चानश्च मे शुक्रश्च मे मन्थीश्च महाप्रियश्च मे वैश्वदेवश्च मे रुद्रश्च मे वैश्वानरश्च मे रुद्रश्च मे धीराजश्च मे इंद्राजश्च मे वैश्वरुद्रश्च मे स्वराकारश्च मे अग्निश्च मे धर्मश्च मे जश्च मे सूर्यश्च मे प्राणश्च मे सुमेधश्च मे पृथिवीश्च मे दिदिश्च मे द्यौश्च मे शक्वरे रङ्गुलयोजश्च मे यज्ञेन कल्पन्तां वृक्ष मे
ओम रुद्राय नमः ओम भूतपतये नमः ओम सानवे नमः ओम अहिर्बुद्ध्याय नमः ओम दिगंबराय नमः ओम अष्टमूर्तये नमः ओम अनेकात्मने नमः ओम सात्विकाय नमः ओम शुद्धविग्रहाय नमः ओम शाश्वताय नमः ओम खंडपरशवे नमः ओम अजाय नमः ओम पाशविमोचकाय नमः ओम मृडाय नमः ओम पशुपतये नमः ओम देवाय नमः ओम महादेवाय नमः ओम अव्ययाय नमः ओम हरये नमः ओम पोषकर्तवे नमः ओम अव्यग्राय नमः ओम दक्षाध्वरहराय नमः ओम हराय नमः ओम भगनेश्वरवे नमः ओम अव्यग्राय नमः ओम सहस्राक्षाय नमः ओम सहस्रपादवे नमः ओम अभोगवत्सलाय नमः ओम अनंताय नमः ओम तारकाय नमः ओम श्री परमेश्वराय नमः विदलं त्रिगुणाकारं त्रिनेत्रं चतुर्यायुधं विजयमपापसंहारं एकबिल्वं शिवार्पणं शाखैः बिल्वपत्रैश्चाच्छुद्रैः कोमलैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं अघोरपापसंहारं एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुलोचने अर्धशिवरूपाय एकबिल्वं शिवार्पणम् ओं निधनपतये नमः ओं निधनपदान्तिकाय नमः ओंकाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः ओं हिरण्यलिङ्गाय नमः वरुणाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः दीपानि मन्त्रं पवित्रं श्रीरुद्रदेवताभ्यो नमः नानाविध परिमलपत्रपुष्पाणि बिल्वदलानि समर्पयामि धूपं पुष्पं वेद पुष्पान् प्रयावान् पशुमान् भवति चन्द्रमावा पुष्पं पुष्पवान् प्रयावान् पशुमान् भवति सेवन्तिका बकुलजं भगवानलाब्जैः पुन्नागजाजिकरवीरकराळपुष्पैः बिल्वप्रवालकुसमीदलमालिकाभिः स्वां पूजयामि जगदीश्वर मे प्रसीद
ఓం వనస్పతిరసోపేతో గంధాధ్యోతమః ఆగ్రేయ సర్వదేవానాం ధూపోయం ప్రతిదృశ్యతాం. ఓం ధూర్వధూర్వంతం ధూర్వదం యోస్మాన్ ధూర్వదితం ధూర్వయం వయం ధూర్వామః. శ్రీరుద్రదేవతాభ్యో నమః. దివ్యధూపమాగ్రాపయామి. గంట గంట కొట్టండి. కామేశ్వరో వై శ్రవణో దదాతు. ఓం తత్సత్యం. ఓం తత్సర్వం. రుద్రస్వం విష్ణుస్వం బ్రహ్మస్వం ప్రజాపతే. సువర్ణ దివ్యమంత్రపుష్పాంజలిం సమర్పయామి. ఓం హస్తే కురంగం గిరిమధ్యరంగం శృంగారితాంగం గిరిజానుసంగం అక్షతలే మూర్ధేంద్రంగం మదనాంగభంగం శ్రీశైలలింగం శిరసా నమామి. ఓం వందే శంభుమహాపతిం సురపురం వందే జగత్కారణం వందే పున్నగభూషణం మృగధరం వందే కుజూనాంబయం వందే సూర్యశశాంగవన్హినయనం వందే ముకుందప్రియం వందే భక్తజనాశ్రయం చ వరదం వందే శివం శంకరం. శ్రీరుద్రదేవతాభ్యో నమో నమః. ఆత్మప్రదక్షిణ శిరసా ప్రదక్షిణ నమస్కారాన్ సమర్పయామి. యత్పూజితం మయా దేవా పరిపూర్ణం తదస్తు తే. అనయా ధ్యానావాహనాది వార్షికోత్సవాంగత్వేన ఆదో శంకరజయంతి పర్వదినకాలే శ్రీ రుద్రమూర్తిదేవతా విశేష అర్చన పూజనేన భగవాన్ సర్వాత్మకः సర్వం శ్రీ భ్రమరాంబా సమేత శ్రీ మల్లికార్జునస్వామి స్వరూప శ్రీ రుద్రదేవతా సుప్రీతా సుప్రసన్నా వరదా భవతు. ఏతత్ఫలం శ్రీ పరమేశ్వరార్పణమస్తు. జయ హర నమః పార్వతీపతయే శివ హర హర మహాదేవ. జయ శ్రీ జలమల్లికార్జున స్వామి నమామీశమీశాన నిర్వాణ రూపం విభుం వ్యాపకం బ్రహ్మవేదస్వరూపం అజం నిర్గుణం నిర్వికల్పం నిరీహం చిదాకారమాకాశవాసం భజేహం. నమామీశమీశాన నిర్వాణ రూపం విభుం వ్యాపకం బ్రహ్మవేదస్వరూపం. నిరాకారమోంకారమూలం తురీయం గిరాజ్ఞానగోతీతమీశం గిరీశం కరాళం మహాకాలకాలం కృపాలం గుణాగార సంసార సారం నతోహం. తుషారాద్రి సంకాశ గౌరం గభీరం మనోభూతకోటి ప్రభాసీ శరీరం స్ఫురన్ మౌలి కల్లోలిని చారు గంగ రసస్థాల బాలేందు కంఠే భుజంగ. చలత్కుండలం శుభ్రనేత్రం విశాలం ప్రసన్నాననం నీలకంఠం దయాళం మృగాధీశ చర్మాంబరం ముండమాలం ప్రియం శంకరం సర్వనాథం భజామి.
प्रचण्डम् प्रकृष्टम् प्रगल्भम् परेशम् अखण्डम् भजे भानुकोटिप्रकाशम् त्रयीशूलनिर्मूलनम् शूलपाणिम् भजेऽहम् भवानीपतिम् भावगम्यम् कलातीत कल्याण कल्पान्तकारी सदा सज्जनानन्ददाता पुरारिः चिदानन्द सन्दोह मोहापहारि प्रसीद प्रसीद प्रभो मन्मधारिः न यावत् उमानाथ पादारविन्दम् भजन्तीह लोके परे वानराणाम् न तावत् सुखम् वापि सन्तापनाशम् प्रसीद प्रभो सर्वभूताधिवास न जानामि योगम् जपम् नैव पूजाम् नतोऽहम् सदा सर्वदा देव तुभ्यम् जराजन्म दुःखौघतातप्यमानम् प्रभो पाहि शापान्नमामीश शम्भो रुद्राष्टकमिदम् प्रोक्तम् विप्रेण हरतुष्टये ये पठन्ति नरा भक्त्या तेषाम् शम्भुः प्रसीदति।